अथवा योगिनामेव अथवा योगिनामेव अथवा योगिनामेव कुले भवति धीमतां कुले भवति धीमतां कुले भवति धीमताम् एतद्धि दुर्लभतरम् एतद्धि दुर्लभतरम् एतद्धि दुर्लभतरम् लोके जन्म यदीदृशम् लोके जन्म यदीदृशम् लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् अथवा योगिनामेव कुले भवति धीमताम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम्।